अग्ने क्षयद्वीराय सुम्नमस्मे ते अस्तो रक्षायनो अरिजदेव ब्रूयदाजनः शर्म यच्छद्विपरः सहस्रदं गर्तसदं युवानं मृगन्न भीममुपहत्वमुग्रम् मृडायरित्रे रुद्रस्तवानो अन्यङ्गे अस्मन्निपबन्धु सेनाः परिणो रुद्रस्य हेतर्वृणक्तो परित्रेषस्य गुम्हतिरघायो अवस्थिरा भगवद्भ्यस्तनुष्टमेष्टस्तोकाय तनयाय मृडय मेढुष्टमशिवतमशिवो नः सुमना भवान् परमे वृक्षाय धन्विधाय कृत्तिम् वसान आचरपिनाकम् दिव्रतागहे विगिरिजविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगम् एतयोर्ण्यमस्मन्निव बन्धुकाः सहस्राणि सहस्रधा बाहुवोऽस्मरहेतयः तासामीशानो भगवः पराचीनामुखाकृते सहस्राणि सहस्रयो ये रुद्रादिभूम्याः येषागुम् सहस्रयोजने वदन्वानि तन्मते अस्मिन्महत्यन्तवेऽन्तरिक्षे भवाधि नीलग्रीवाः श्रीकण्ठाः सर्वाः क्षमायताः नीलग्रीवाः श्रीकण्ठादिवगो रुद्राल्पस्थिताः ये वृक्षेषु तस्मिन् जला नीलग्रीवा विलोहिताः ये भूतानामधिपतयो ऋषिकाशक्तभर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विमलो जनाः ये पथाम् परिरक्षय हैलकृताय व्युदः ये तीर्थानि प्रचलन्ति सगावन्तो निरङ्गिणः य एतावन्तस्य भूयागुंसस्य जतो रुद्राविधस्थिते तेषागुम् सहस्रयोजने वसन्वानि तन्मते नमो नमस्ते नो यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृताः यो रुद्रो अग्नो यो अप्सुयवोषधीयो रुद्रो विश्वाभुवनानिवेश तस्मै रुद्राय नमो अस्तु तमुष्टे यस्मिनस्तु धन्वायो विष्णुत्यक्षजलिभेषजस्य यक्षामहेतो मनसाय रुद्रन्नमो देवमसुरम् नमस्य अयम् मे हस्तो भगवानयम् मे भगवत्तरः अयम् मे विश्वतेन योजनम् शिवाभिमर्शनः ये सहस्रायुधम् पात्रामृत्यो मत्याशम् भवे आयज्ञस्य मायकासकमहे नृत्यवे स्वाहा नृत्यवे स्वाहा शान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युम् मे पाहि सदा शिवो ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमण्यवपुतो दैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इषः शिवतमा शिवम् बभूवते धनुः शिवाशरव्यायातपतयानो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पावकाशिनी तयानस्तनुभाषन्तमया गिरिशन्ताभिचाकशी यामि गिरिशन्तहस्ते विवश्यस्तवे शिवाम् गिरित्रताम् गुरुमाहि गुंसे पुरुषम् जगते शिवेन वदसात्ता गिरिशाच्छा वदामसि यथा न
यः सर्वविज्जगदयक्ष्मनो सुमना असदे अद्यवोचदति भक्ता प्रथमो देव्योऽभिषके अहीगश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः असो यस्ताम्रो अरुणौदभ्रस्सु मङ्गलः ये चेमादो रुद्रा अवितो दिक्षुश्रिताः सहस्रसो वैधागुण्ठेरहीमहे असो यो वसत्परिनीरग्रीवो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुतहार्यः उदैनम् विश्वा भूतानि च दृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य तत्त्वानोऽहं तेभ्यो तरन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्निहोर्जा यास्त्वदेहस्त इषवपराता भगवो वपाय अवतप्यतनुष्टनो सहस्राक्षसतेषु ते निषेर्यशल्यानाम् मुखाशिवो न सुमना भवान् विद्यम् तनकवर्तिनो विशल्यो बाणवागुण्डुता अनेशन्नस्येषव आहुरस्य निषङ्गलिः यादे हेतुम् मे दुष्टमहस्ते बभूव वेदनुः तयास्मान् विश्वदस्मयक्ष्मया परिभुरा नमस्ते अस्त्वायुधाय नारदाय विष्णवे उपाभ्यामुदते नमो बाहुभ्याम् तव तन्मने परिदेशन्मनो हेतिरस्मान् गृणक्तु विश्वतः अतो यैषतिस्तपादे अस्मन्निधेहितान् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये निशान्त्यपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमस्तस्मिञ्जराय श्रीमते पतीनाम् पतये नमो नमो बभ्रुषाय दिव्याधिनेन्नाथाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवत्यहेद्यै जगताम् पतये नमो नमो रुद्राय तदादिने क्षेत्राणाम् पतये नमो नमस्तूताय हन्याय गणानाम् पतये नमो नमो लोहितायस्तपतये क्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वायुवस्कृताय औषधीनाम् पतये नमो नमः उच्चैर्घोषाय क्रन्दयते वत्तीनाम् पतये नमो नमः कृष्णवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनाम् पतये नमो नमः कौसुभाय निषङ्गिणे सेनानाम् पतये नमो नमो निषङ्गिन इषधिमते तस्कराणाम् पतये नमो नमो वञ्चते स्थायूनाम् पतये नमो नमो निचेरवे परिजरायारण्याणाम् पतये नमो नमस्त्रिकाभिभ्यो जिगागुंसभ्यो मुष्णताम् पतये नमो नमोऽसि मध्यो नक्रञ्जलभ्यः पतये नमो नमो उष्णीषिणे गिरिजराय गुरुञ्चानाम् पतये नमो नम इषमध्यो दन्वाभिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसर्जद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नम आशीनेभ्यश्च यानेभ्यश्च वो नमो नमस्तवभ्यो जागदभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वेभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यश्च वो नमो नमो दृश्येभ्यो दृश्यपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यो
क्षुल्लकेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यस्तेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यश्च सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निरालेभ्यश्च वो नमो नमः इषकृभ्यो रङ्गकृभ्यश्च वो नमो नमो मृगयुभ्यश्च वो नमो नमः श्रभ्यश्रपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः प्रपद्ये च व्युत्तरेणाय च नमः सहस्राक्षाय च शतकर्मणे च नमो द्विषाय च द्विविधाय च नमो मेरुत्तमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संदर्धने च नमो अग्र्याय च प्रथमाय च नमः आसवे चागिराय च नमः शीघ्रियाय च शीघ्राय च नमः पूर्ण्याय च शून्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च बगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च सजन्याय च नमो याम्याय च क्षेम्याय च नमो उर्वल्याय च कल्याय च नमः सोत्याय च वसाण्याय च नमो रण्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च विन्दते च नमो वर्मिने च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने चेतुदिमते च नमः तीक्ष्णे चायुधिने च नमः स्वायुधाय च च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूद्याय च तरस्याय च नमो नाद्याय च वैशन्दाय च नमः कूप्याय च वट्याय च नमो वश्याय च नमो मेध्याय च विद्युत्याय च नमः ईध्र्याय च भप्याय च नमो त्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च हर हर नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च नमस्कराय च नमः शिवाय च शिवकराय च नमस्तीर्थ्याय च पूर्याय च नमः पार्याय च भार्याय च नमः प्रचरणाय चोत्तरणाय च नमः आचार्याय च आद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रभार्याय च नमः हिरण्याय च प्रपद्याय च नमः किकुंशिलाय च क्षयणाय च नमः कवर्दिने च पुलस्तये च नमो दोष्प्याय च गृह्याय च नमः स्कल्प्याय च गेह्याय च नमः गर्वरेष्ठाय च नमो सृजय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च विद्याय नमो लोप्याय च रप्याय च नमः ऊर्जाय च भूम्याय च नमः प्रम्याय च नमो वकुलमानाय च विघ्नते च नमः आतिथितते च प्रक्किदते च नमो वक्किरिकेभ्यो देवानागमृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्तकेभ्यो नमः आनिरहतेभ्यो नमः आमीपत्केभ्यः चापे अन्तरस्वते दरिद्रण्डिकदोषितान् येषाम् पुरुषाणाम् येषाम् पशूनाम् माभेर्मारो येषाम् किञ्चनाममते या ते रुद्रशिवा तनो शिवा विश्वाह भेषसी
भेणजीतया नो मृडजीवसे इमागं रुद्राय कवचे कवर्तिने क्षयद्वीराय प्रवरामहे मगिम् यथा दशमषद्दिवदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननादरा मृणानो रुद्रो नमयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोऽस्यमनुरायते पिता श्यामतवरुद्रप्रणीतो मानो महान्वमुतमानो अर्भकं मानवक्षन्दमुतमानवक्षितम् मानो वदेपितरं नोतमातरं प्रियामानस्तनवोर्धैर्यः मानस्तोगेतनये मान आयुधि मानो दोषमानो अश्वेषु ईरिषः वीरान्मानो रुद्रभावितो वधीरः विष्मन्तो नमसा विधेमते आरात्ते भोग्नमुतपूर्णग्ने क्षयद्वीराय सुम्नमस्मेते अस्तो रक्षाजनो अनिजदेव प्रोच्यदाजनः सन्मयच्छद्दिवनः स्वयत्कृतं रक्ततरं युवानं जगन्नभीममुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते मन्निभवन्तु तेनाः पर्णो रुद्रस्येतमृणत्ववरिष्ठेतस्य दुर्मदलक्षायोः अवस्थिरामगलभ्यस्तनुष्वमेकतोरायतनयायमया मेधष्टमशिवदमशिवो न स्वमना भवान् परमेक्षायुसन्निधाय कृत्यं वसानहाय विनागं निव्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवान् यासे सहस्रगुण्येतयोन्यमस्मन्निमबन्धुताः सहस्राणि सहस्रभाबाहुवो स्वयहेतयः काशामीशानो भगवत्पराचीनामुखाकृतिः सहस्रयो ये रुद्राधिभूम्याम् येषामो सहस्रयो जनेन धर्माणि तन्मसि अस्मिन्महत्यन्नवेन्दरिक्षे भवादि नीलग्रीवाश्रिदिगण्डाः सर्वाः क्षमाजराः नीलग्रीवाश्रिदिगण्डादिमनो रुद्रामुपश्रिताः ये वृक्षेषु तस्मिन् जला नीलग्रीवा विलोहिताः हे भूतानामधिपतयो विशिखाचक्रवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु विभगो जनान् ये पथाम्बलिरक्षयैलपुराय व्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः यजेतावन्तश्च भूजागुन्तस्य दिशो रुद्राविदस्थिते तेषागुं सहस्रयोजनेव धर्माणि न जन्मसि नमो रुद्रेभ्यो ये पृथिव्यानि येऽन्तरिक्षे ये दिवि येषामन्नमो वर्षमिषमस्तेभ्यो दश प्राजेर्दश दक्षिणा दश प्रतीजेर्दशोगीजेर्दशोर्ध्वास्तेभ्यो नमस्ते नोऽन्वयं तुतेयं ग्रीष्मो यस्य नोद्वेष्टिनं दोजं वेददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् पूर्वार्कमिवन्दनान् मृत्योर्मुक्षीयमामृताः यो रुद्रो अग्नो यो अप्सुयोषधीश यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो हस्तो तमष्टिः यस्य षट्कधन्वायो विश्वस्यक्षयति भेदजस्य यक्ष्वामहेशो मनसाय नमो निर्देवमसुरं तवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशयोऽयं शिवाभिमर्शनः ये सहस्रमयुतं वाचा मृत्यो भक्त्याय हन्तवे आर्यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरतिरुद्रो मा विशान्तकः तेनान्येनाव्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तदा शिवो अग्ना विष्णो सजोषधे मावद्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतम् वाजस्य मे प्रथमस्य मे प्रजतिश्च मे प्रजितिश्च मे धीतिश्च मे कृतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे
सृजश्च मे ज्योतिश्च मे सुपश्च मे प्राणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षुश्च मे बलं च मवोयश्च मे सहश्च महादिश्च मे च महात्मा च मे तनोश्च मे जन्मज मे वर्मज मेऽङ्गानि च मे स्थानि च मे पुंसि च मे शरीराणि च मे ज्येष्ठ्यं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे धेमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे सन्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे विनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे मनुष्यं च मे सुतं च मे सुपतं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्त्यश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियं च मे दुकामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे जन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सूश्च मे शीलं च मे लयश्च मरुतं च मे मृतं च मे यक्षं च मे नामयच्च मे दीवाकुश्च मे स्वायत्तं च मे नमित्रं च मे भयं च मे सुतं च मे शयनं च मे सोषा च मे सुदिनं च मे ओर्च मे सोन्नृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सतीतिश्च मे कृतिश्च मे वृष्टिश्च मे चैत्रं च महोद्भिज्यं च मे रजश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भोजश्च मे मूर्मधरं च मे क्षजश्च मे गोयवाश्च मे च मे क्षुश्च मे व्रीहयश्च मे आश्च मे माटाश्च मे तिलाश्च मे मुक्ताश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामागाश्च मे नीवागाश्च मे अस्मा च मे मृत्तिका च मे गणयश्च मे पर्वताश्च मे शिखदाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीतं च मे त्रिपुश्च मे श्यामं च मे लोहं च मे ज्ञश्च महापश्च मे औषधयश्च मे कृष्णपथ्यं च मे कृष्णभज्यं च मे राम्याश्च मे पशवारिण्याश्च इन्द्रस्य मे रौश्च इन्द्रस्य मे दिशश्च महीन्द्रस्य मे मूर्ध्वा च महीन्द्रस्य मे प्रजापतिश्च महीन्द्रस्य मे अगोंसुश्च मे रश्मिश्च मे लाभ्यश्च मे धिपतिश्च महुवागुंसुश्च मे इन्द्रयामश्च महेन्द्रवायवश्च मे मैत्रावर्णश्च महाश्विनश्च मे मृगस्वारश्च मे शुक्रश्च मे मन्थी च महाग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे निग्राह्याश्च मायिन्द्राग्रश्च मे वैश्वदेवश्च मे मरुद्गीयाश्च मे माहेन्द्रश्च मादित्यश्च मे सारस्वतश्च मे वौष्णश्च मे वाग्मीवतश्च मे महानियोजनश्च मे यद्मश्च मे वैश्च मे वेदश्च मे धिष्णयाश्च मे धृतश्च मे नवदाश्च मे प्रवाणश्च मे स्वरणश्च मौवरदाश्च मे धिषणे च मे द्रोणकरथश्च मे वायव्यानि च मे भूतभृत्य माधवनीयश्च महाग्नीन्द्रं च मे यज्ञानं च मे ग्रहाश्च मे तदश्च मे मुरोडाश्च मे मकराश्च मे मरुधश्च मे स्वगाकारश्च मे अग्निश्च मे कर्णश्च मे अग्नश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवीश्च मे दिश्च मे दिविश्च मे द्यौश्च मे शर्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृच्छ मे साम च मे सोम च मे यश्च मे दीक्षा च मे तपश्च मरुदुश्च मे होरात्रयो होरवृष्ट्याप्रहत्रसन्दरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्रिवी च मे दिव्यवाच्च मे दिव्यौही च मे पञ्जाबिश्च मे पञ्जाबी च मे
त्रिवत्सश्च मे त्रिवत्साश्च मे त्रिवत्सवाच्च मे त्रिवौहि मे अष्टवाच्च मे पष्टौहि च मवृक्षा च मे वसाच मे गभश्च मे वेहश्च मे नद्वाञ्च मे धेनुश्च मायुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां बाणो यज्ञेन कल्पतां यानो यज्ञेन कल्पतां चक्षुः यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे सहस्रश्च मे षोडश मे द्वादश मे षोडशश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे त्रिंशच्च मे चतुर्विंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चत्वारिंशच्च मे वाचश्च प्रथमश्च द्वितीयश्च तृतीयश्च चतुर्थश्च भुवनश्चाधिपतिश्च इडादे बृहस्पतिरुत्थामदानि शकुनिर्दिष्टे देवासुतोक्तवाय प्रतिमा धर्माय मधुमयिष्ये मधुरयिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमतीं देवेभ्यो वाचमुद्याशकं शुश्रूषेण्यां मनुष्येभ्यस्तं देवाः वन्दु शोभायै पितरो न वदन्तो ॐ शान्ति शान्ति शान्तिः पुरुषसूक्तम् ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वशेषानः यदन्येनातिरोहति एतावानस्य महिमा अतो जायादित्य पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽद्रवुतैः पुरुषः पादोऽस्येहाभात् पुनः ततो विश्वं व्यक्रामद शासनानशने अभि तस्मात् विराजजायत विराजो अभिपूरुषः स जातो हत्यरिच्छत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्थः शरद्धविः सप्तास्यासन्वरिधयः त्रिसप्तसमितकृताः देवाय यज्ञं तन्वानाः अबध्नन् पुरुषं पशुम् यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवाः यजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वभूतः संवृतं वृषदाज्यम् पशुभिस्तागश्चक्रे वायुव्याने आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः ऋषः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्व अजायन्त एके चोभयाततः गावोऽजज्ञिरे तस्मात् जाताः जावयः यत्पुरुषं व्यततुः हरिदाव्यकल्पयन् मुखं किमस्य कौ बाहु काहूरूपादावुच्छेदे ब्राह्मणोऽस्य मुखमासीत्
बाहुराजन्यकृतः ऊरू तदस्य यद्वैश्यः पद्भ्याम् शूद्रोऽजायत चन्द्रमा मनसो जातः चक्षुः सूर्योऽजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यामासीदन्तरिक्षम् ज्येष्ठोऽद्योत्सवतरा पद्भ्याम् भूमिर्विश्वश्रोत्राहारे तथा लोकागुम् अकल्पयन् वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् नमस्तु पारे सर्वाणि रूपाणि विचित्र्यधीरः नामानि कृत्वाभिमगनयदास्ते दाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् कलिशस्य हस्रः तमेवम् विद्वानमृतयः भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञायनम् तदेवाः तानि धर्माणि प्रथमान्यासन् ते हनाहम् महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूतपृथिव्यैरसाश्च विश्वकर्मणः समवर्ततादि तस्य द्रष्टावितद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृतयः भवति नान्यः पन्थाय विद्यते यनाय प्रजापतिस्य रतिगर्भे हन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजायन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्यः तपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋजम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वशे व्रीश्च ते लक्ष्मीः समज्ञोः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यातम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण तच्छञ्जोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् दिगातु भेषजम् सन्नो अस्तु द्विपते सञ्चतुष्पते ॐ शान्तिः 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 ॐ सहस्रशीर्ष देवम् विश्वाक्षम् हिरण्यवन्नाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमरवगामिनी यस्याम् हिरण्यम् विन्देयम् कामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् अस्तिनादप्रबोधिनी त्रयम् देवीमुपह्वये श्रीमादेवीर्जुषदा कान्तोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् दृग्धाम् दप्रयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासानि यशसा ज्वलन्तीम् श्रियम् लोके देवदुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये अलक्ष्मीम् मेन दश्यताम् ताम् वृणे आदित्यवर्णे तवतोऽधिजातो वनस्पतिस्तव वृक्षोरबिल्वः तस्य फलानि तवनानुदन्तु मायान्तरायस्य वाक्या अलक्ष्मीः उपैतु माम् देवसः कीर्तिश्च मणिनादः प्रातभूतोऽस्मिताश्रेष्ठिम् कीर्तिवृद्धिम् ददातु मे श्रुत्विवासावनाम् ज्येष्ठावलक्ष्मीम् नाशयाम्यहम् अभूतमसमद्भिम् च शतपाण्डृङ्गमेघात् गन्धद्वाराम् सुराधरिणाम् नित्यपुत्राम् प्रगणीः ईश्वरीम् सर्वभूतानाम्
वह्वये श्रियम् मनसः काममातूतिम् वाजः सप्तमशीमहि वसूनाम् रूपमन्यस्य मयिश्रेश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् दासय मे कुले मातरम् पद्ममालिनी आवश्रितम् स्वस्तिग्धानि चक्रीतव समे गृहे निजदेवेन मातरम् श्रियम् वासय मे कुले आर्द्राम् यष्करणीम् पुण्यम् सुवर्णाम् हेममालिनीम् विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ जातवेदसे सुनमामसो ममरातीयतो निदहादिवेदः सनः परिषदति दुर्गाणि विश्वानावे वसन्तम् दुरितात्यग्निः तामग्निवर्णाम् तपसाज्ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीकुम् शरणमहम् प्रपद्ये तरसे नमः अग्ने त्वम् वारयानव्यो अस्मान् स्वस्ति विदधि दुर्गाणि विश्वान् भूस्य पृथ्वी बहुलानर्वेव वातोदाय धर्याय संयो विश्वानि नो दुर्गः यातवेदस्सिन्धन्नावादुरितादिवर्षे अग्ने अग्निवन्मनसा गृहाणो अस्माकम् दोद्यवितादनूनाम् प्रतनाचितनो सहमानमुग्रमग्निमूहमेव परमान् सदस्ताते सनः परिषदति दुर्गाणि विश्वाक्षामदेवो अधिदलितात्यग्निः प्रत्नोषि गमेभ्यो अग्रेषु सनाच्च होतानम् यच्छ सत्सि स्वान्याग्ने तनुवम् विप्रयस्वास्मभ्यर्यतो भगमायस्वात् गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्रविष्णो ननुसञ्जतेमाः नागस्य वृष्टमपि सम्पसानो वैष्णवीम् लोकनिहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् ॐ मेधादेवी कृतमाणानामालात् विश्वानि भद्रा सुमनस्यमाना दयागुणागमाना दुर्गाम् बृहत्तदेम विदधे सुवीराः तया दुष्टविर्भवति देवि तया ब्रह्माण्डश्रीरुतत्वया तया दुष्टश्चित्रम् चित्रदेव सुधानो जडस्तद्रविणो न मेधे मेधाम् नलिंसो ददातु मेधाम् देवी सरस्वती मेधाम् मे अश्विना भुभावदत्ताम् दुष्करस्रजा अप्सरासु त्रया मेधा गन्धर्वेषु च जन्मनः दैवीम् मेधा सरस्वती सामाः मेधा सुरभिर्जुषभागस्वाहा आमाहम् मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीजगम्या ओर्जस्वती वयसा बिन्दमाना सामाहम् मेधा सुप्रतीकाजुषन्ता मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो ददातु मयि मेधाम् मयि प्रजाम् मयीन्द्रियम् ददातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो घ्रायो ददातु मातरकायै च विद्महे महासरस्वत्यै च धीमहि तन्नो वाणी प्रचोदयात् ॐ शान्तिः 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 सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः अघोरेभ्यो खगोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशवेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय
सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपति ब्रह्मा स शिवो मे अस्तु सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः हर हर नमः पार्वतीपतये हर हर महादेव दत्तायामि ब्रह्मणां नमः सदास्ते यमानो हविर्भे अहेडमानो वर्णेह बोध्यगतं नमानाय प्रमोढीः अस्माद् दीक्षकं भाते ॐ येषो शङ्खादीर्थेषु वर्णसहित श्रीरुद्राय नमः समस्तोपचारान् समर्पयामि அந்த தீர்த்தம் கொஞ்சம் எடுத்து பின்னாடி மூவ் பண்ணிட்டா அந்த கிண்ணத்தை அங்கே வச்சு எல்லாத்தையும் வந்து பக்கெட்டில் போடலாம். சரி, அப்புறம் நம்ம கராஜில் வச்சு வெளியில் போட்டுடலாம். இப்போதைக்கு மூவ் பண்ண சொல்கிறேன். వెళ్ళి ఆపకు పెట్టండి, ఇక్కడ పెట్టండి. நல்லா முடிச்சுட்டேன்னு அவங்க ஐயோ நீங்க அவங்களுக்கு ஒரு கூட இருந்தா நான் காட்டு இங்கே வைங்க, பக்கத்துலேயே வைங்க, பக்கத்துலேயே வைங்க. கேர்ஃபுல் అంతే. మీరు నించొనే ఉండండి. ఓకే, ఏమనుకోండి, కొద్దిగా దీన్ని ఎక్కడ మూవ్ చేయండి చూద్దాం. కొద్ది లోపలికి రండి. మీరు నించోండి. పవన్ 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 సరే, పర్వాలేదు. పవన్ విఘ్నేష్ రా, విఘ్నేష్ రా, பவன் பவன் இருக்குதா? அதை நீங்கள் அவள் எடுத்து கொடுப்பான் உங்களுக்கு. నాన్న అక్కడ కూర్చో, అక్కడ కూర్చొని ఒక్కొక్కటే బ్యాలెన్స్గా నా చేతిలో ఇవ్వాలి. రెండు చేతులతో పట్టుకోవాలి, రెండు చేతులతో పట్టుకోవాలి, గట్టిగా పట్టుకోవాలి. ఓకే, చెయ్యి. ఓం కొద్ది ఫ్రంట్కి రైజ్గా ఉంటుంది. మెదువుగా స్వామికి ఇదే విషయం ఉన్నాను. అమ్మ నీకు అవసరం పెట్టుకోవాలి. ఓ నెక్స్ట్ వన్ తీసుకోరా. ఓం దేవస్ ఇంత కై ఉండగా ఇంత ఎక్కడ ఉండాలి. ఓం దేవస్య తాళమిదు ప్రథమే అశ్వినోర్బాహుభ్యాం ఓష్ణోహస్తాభ్యాం అశ్వినోర్భైషజ్యేన దేవసే బ్రహ్మవర్చసాయాభిడించామి. దేవస్య తాళమిదు ప్రథమే అశ్వినోర్బాహుభ్యాం ఓష్ణోహస్తాభ్యాం సరస్వత్యై భైషజ్యేన వీర్యాయాన్నాద్యాయాభిరించామి. దేవస్య తారమిదు ప్రథమే అశ్వినోర్బాహుభ్యాం ఓష్ణోహస్తాభ్యాం సరస్వత్యై భైషజ్యేన వీర్యాయాన్నాద్యాయాభిరించామి. దేవస్య తారమిదు ప్రథమే అశ్వినోర్బాహుభ్యాం ఓష్ణోహస్తాభ్యాం సరస్వత్యై భైషజ్యేన వీర్యాయాన్నాద్యాయాభిరించామి. దేవస్య తారమిదు ప్రథమే అశ్వినోర్బాహుభ్యాం ఓష్ణోహస్తాభ్యాం ఇంద్రస్యేంద్రియేణ శ్రియయ్యసేవలాయాభిరించామి. వాజినో సోమగో రాజానం వరుణమగ్నిమన్వారభామహే. ఆదిత్యాని విష్ణుదో సూర్యో బ్రహ్మాణం చ బృహస్పత్యో. దేవస్య తాళమిదు ప్రథమే అశ్వినోర్బాహుభ్యాం ఓష్ణోహస్తాభ్యాం సరస్వత్యై వాజోయం దుర్యంత్రేణాగ్నే సామ్రాజ్యేనాభిడించామీంద్రస్య సామ్రాజ్యేనాభిడించామి. బృహస్పతేః సామ్రాజ్యేనాభిడించామి. ఆయురాశాస్తే సుప్రజాస్తమాశాస్తే సజాతవనస్య
अस्ते यदनेन हविषाचा अस्ते तदस्यात् तदृध्यात् तदस्मै देवार कुर्चेत तीसुरा तदस्मै देवारासन्तान् द्रुपदादिवेन्ममचानः स्विन्नस्तात्मलाधिवा भूतं पवित्रे देवाज्ञो आपश्वन्धन्तो मैनसः भोर्भुवस्तु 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 वः प्रतिपूरुषमेककपालान्निर्भवत्येकमतिलिग्नौ यावन्तो गृह्यास्मस्ते यावन्तो गृह्यास्मस्ते भ्यग्गमकरं वसो नानो सन्नाभिगन्मयजमानस्य सन्नमे यच्छैक एव रुद्रो न द्वितीयाय तस्मादुस्ते रुद्रवधुस्तञ्जुषस्वैषते रुद्रभागः सहस्रस्वाम्बिकया तञ्जुषस्वभेडजङ्गमेश्वाय पुरुषाय भेडजमथो अस्मभ्यं भेडजनो सुभेडजं यथा सति स्वगं मेधाय मेष्या अवाम्बरुद्रमदिमत्यवदेवन्द्रियम्भगो यथा न श्रेजधक्करत्यथा न पशुपधक्करत्यथा नो व्यवसाययावे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनो उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् एष ते रुद्रभागस्तञ्जुषस्व तेनावसेन पदो मोजवतो देह्यवतदजन्म विनाकहस्तकृत्तिवासाः प्रतिपूर्णमेककपालान्निर्भवति जाता एव प्रजा रुद्रान्निरवधयते जाता एव प्रजा रुद्रान्निरवधयते एकमतिरिक्तो जनिष्यमाना एव प्रजा रुद्रान्निरवधयते एककपाला भवन्ति एकदैव रुद्रन्निरवधयते नाभिघारयति यदभिघारयेते अन्तरवचारिणगो रुद्रं कुर्यात् एकोन्मुखेन यन्ते तद्भिरुद्रस्य भागधेयमोः इमां दिशयन्ते एषा वै रुद्रस्य दिगे स्वायादेवदिग्रुद्रन्निरवधयते ॐ शान्तिः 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 ॐ भूर्भुवस्तु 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 वः भूर्भुवस्तु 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 वः अमृताभिषेको अस्तु ॐ देवस्यत्तादविदु प्रथमे अश्विनो हारबाहुभ्यां वोष्णो हस्ताभ्यां भूर्भुवस्तु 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 वः भूर्भुवस्तु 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 वः अमृताभिषेको अस्तु शिवाभिषेको अस्तु श्रीरुद्राभिषेको अस्तु तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे अस्तु तदा शिवो हर हर नमः पार्वतीपतये शिवकटाक्षं परिपूर्णम् వచ్చి ఈ చంకలో అట్లే చేయండి బియ్యం పైన సాయంకాలం తీయచ్చు ఈ నాప్కిన్తో అక్కడ కింద శంకర్ నీళ్ళు కొద్దిగా కింద లిస్ట్ చేయి మా లింగాష్టకం ఏమన్నా ఉంటే అందరూ కలిసి పాడేటట్టు
ప్లాన్ చేస్తారా? బుక్ ఉందే ఏమండి ఎత్తుండండి అరవమేమి నిర్మల భాషిత శోభితలింగం జన్మజ దుఃఖ వినాశకలింగం తత్ప్రణమామి సదా శివలింగం దేవముని ప్రవరాచితలింగం కామదహన కరుణాకరలింగం రావణదర్భ వినాశకలింగం తత్ప్రణమామి సదా శివలింగం సర్వసుగంధిసులేభితలింగం బుద్ధివివర్ధనకారణలింగం సిద్ధసురాసురవందితలింగం తత్ప్రణమామి సదా శివలింగం కమహామణిభూషితలింగం మణిపతివేషితశోభితలింగం జన్మదుఃఖ వినాశకలింగం ప్రణమామి సదా శివలింగం కుమసందనలేభితలింగం పంకజహార సుశోభితలింగం సంజిత పాప వినాశకలింగం తత్ప్రణమామి సదా శివలింగం దేవముని సేవితలింగం భక్తి ప్రవేశితలింగం దినకర కోటి ప్రభాకరలింగం తత్ప్రణమామి సదా శివలింగం కదళోపరివేష్టితలింగం సర్వసముద్భవకారణలింగం అష్టదరిద్ర వినాశితలింగం తత్ప్రణమామి సదా శివలింగం వరభూజితలింగం సురవన పుష్ప సదార్చితలింగం పరాత్పరం పరమాత్మకలింగం తత్ప్రణమామి సదా శివలింగం పుణ్యం ఎప్పటే శివసన్నిధౌ శివలోకమవాప్నోతి శివనేన సహ మోదతే అక్కడ ఉంచున్నాను విఘ్నేష్ అక్కడే పెట్టింది వాళ్ళు వస్తారు పిల్లల తర్వాత నేను అమ్మకి చేతులు అక్కడికి ముందుకు వచ్చి లింగాలంతా బాగా కలగండి కొద్దిగా వేడి తీసుకొస్తే జిడ్డుగా ఉంటుంది. మంత్ర చదువులా నీకు పడతా ఎవరు మంత్రం చెప్తారో వాళ్ళ బ్రహ్మచారి అదే బ్రహ్మచారి అజుడులో గురువు వాడు చేయవచ్చు. యాపిల్స్ అంతా దాంట్లో వచ్చేసి యాపిల్స్ అంతా దీంట్లో ఒక సెట్
प्रसाङ्गा कलयति कलुषं माधुवृक्षो स्थितं मुग्धा मेध्यमध्ये कथयति निररां जातरो जातवेदाः यद्वत्वे तत्र दुःखं व्यतयति वेदरां शक्यते केन वक्तुं छन्दव्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो बाल्ये दुःखातिरेको मललितपपुस्तन्यपाने पिपास नो शक्तक्षेन्द्रियेभ्यो भवगुणजनवो जन्दवो मां तुदन्ति नानारोगादिदुःखाद्धृतनपरवशः शङ्करं न स्मरामि छन्दव्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो प्रौढोऽहं यौवनास्ते विषय विषविधर् पञ्चभिर्मर्मसन्धो दष्टो नष्टो विवेकः सुदधन युवति साधु सौख्येन षण्ण शैवी चिन्ताविहीनं मम हृदयमनो मनगर्वाधिरूढं छन्दव्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो वार्धक्ये चेन्द्रियाणां विगतिगतिमधिष्ठादिदैवादितापैः पादेर्योगे वियोगे तनवसितभव प्रौढहीनं च दीनं मिथ्यामोहाभिलषे भ्रमति मने धूतडे ध्यानशून्यं छन्दभ्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो नो शक्यं स्मार्तकर्म प्रतिभगन प्रत्यवायाकुलाख्यं सौदो वार्ता कथं मे द्विजकुलविहिते ब्रह्ममार्गे सुसारे गान्धो धर्मो विचारे श्रवणमननयो किं निदिध्यासितव्यं छन्दभ्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो स्नात्वा प्रत्यूषकाले तपविनिवेदो नाकृतं धाङ्गतोऽयं पूजार्थं वा कदाचिद्बहुतरणगहनदण्डबिल्वीदलानि दानीता पद्ममाला सरसदविकसदा गन्धधूपे सुदत्तं छन्दभ्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो दुर्मं मे दातुरे दसिदहसरे स्थापितं नैवलिङ्गं नो लिप्तं चन्दनाद्ये कनकविरचिते पूजितं न प्रसूनैः धूपे कर्पूरदेवे विदितरसपदे नैव भक्ष्योपहारे छन्दभ्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो दास्वा चित्ते शिवाक्यं प्रचुरदननं नैव दत्तं दितेभ्यो हव्यं ते लक्षङ्गे हुतवदने नाभिदं बीजमन्त्रैः नो तप्तं गङ्गातीरे व्रत जन निजमे रुद्रजापन्नवेदैः छन्दभ्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो चित्वा स्वाने सरोज प्रणवमयुधमत्कुम्बले सूक्ष्ममार्गे शान्ते स्वान्ते प्लीने प्रकटितभवे ज्योतिरूपे पराख्ये लिङ्गे ब्रह्मवाक्ये सकलतनुतरं शङ्करं न स्मरामि छन्दभ्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो नग्नो निसर्गशुद्धश्री गुणविरहितो दत्तमोहान्धकारे नासाग्रे दष्टदिभवगुणो नैतदिष्टः कदाचित् उन्मत्यावस्थया त्वां विगतकलिमलं शङ्करं न स्मरामि छन्दभ्यो मे पराद शिव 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 भो श्रीमहादेव शम्भो छन्दोद्भासितशेखरे स्मरहरे गङ्गाधरे शङ्करे सह्वे भूषितकण्ठकर्णयुगणे नक्षोदवैश्वानरे गन्धस्कर्कितसुन्दराम्बरदे त्रैलोक्यसाराहरे मोक्षार्थं गुरुचित्तवृत्तिमतला मध्यस्थितिं कर्मभिः किं वा अनेन धनेन वाजिगरिभिः प्राप्तेन राज्येन किं वा पुत्रकलत्रविषयेन गेहेन किं गङ्गै दक्षिणबङ्गुरं स्वात्मार्थं गुरुवाक्यतो भजन श्री पार्वती वल्लभम् आयुर्नश्यति यादिक्षयं यौवनं प्रत्यायान्तिगना पुनर्न दिवसा कालो जगत्रक्षकः लक्ष्मी तोय तरंग भंगजवरा विद्युच्छलं जीवनं तस्मात्त्वं वन्दे देहम् उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कविनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदे वन्दे शिवं शङ्करं गात्रं भस्मसितं च हसितं हस्ते कपालं सितं गद्वाङ्गं सजलं सितश्च वृषभकर्णे सिदे कुण्डले गङ्गाफेनसिदा जटा पशुपते छन्दसितो मूर्धनिः सोऽयं सर्वसितो ददातु पापक्षयं सर्वदा।